ॐ अथ देवी माहात्म्यम्। ॐ श्री दुर्गायै नमः। अथ नवमोऽध्यायः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ राजोवाच। विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं। भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच। चकार कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्याधावन्निशुम्भोऽथ मुख्यया सुरसेनया। तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धमतीवासि देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः। चिच्छेदास्ताञ्छरांस्ताभ्यां चण्डिकां स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ। निशुम्भो निशितं खड्गं चर्म चादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम्। ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेद चर्म चाप्यष्टचन्द्रकम्। छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेप सोऽसुरः। तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागताम्। कोपाद्मातो निशुम्भोऽथ शूलं जग्राह दानवः। आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत्। आविध्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति। सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता। ततः परशुहस्तं तम् अमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले। तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव सङ्क्रुद्धः प्रययौ हन्तुमम्बिकाम्। सरथस्तस्तथायुच्यैर्गृहीत परमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः। तमायान्तं समालोक्य देवी शङ्कमवादयत्। ज्याशब्दं चापि धनुश्चकारतीव दुस्सहम् पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना। ततः सिंहो महानादैस्त्याजितेभ महामदैः पूरयामास गगनं गान्तथैव दिशो दश। ततः काली समुत्पत्य गगनं क्ष्मामताडयत्। कराभ्यां तन्निनादेन। प्राक्स्वनास्ते तिरोहिताः। अट्टाटहासमशिवं शिवधूती चकारः तैः शब्दैरसुरास्त्रे शुम्भः कोपं परं ययौ। दुरात्मं स्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः। शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया। सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिस्वनो घोरो जितवानवनीपते। शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेद स्वशरैरुग्रैः शतशोऽथ सहस्रशः। ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम्। स तदा विहतो भूमौ मूर्छितो निपपातः। ततो निशुम्भः सम्प्राप्य चेतनामातकार्मुकः। आजघान शरैर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनाम् अयुतं धनुजेश्वरः। चक्रायुधेन दितिजश्छादयामास चण्डिकाम्। ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः सायकांश्च तान्। ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैहन्तुं दैत्यसेना समावृतः। तस्या पतत एवाशु गदां चिच्छेद चण्डिका। खड्गेन शितधारेण स च शूलं समाददे। शूलहस्तं समायान्तं निशुम्भममरार्धनं हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका। भिन्नस्य तस्य शूलेन हृदयान्निःसृतो परः। महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन्। तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः। शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि। ततः सिंहश्चखादोग्रं दंष्ट्राक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवधूती तथा परान्। कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुर्महासुराः। ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः। माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे। वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि। खण्डं खण्डं च चक्रेण वैष्णव्या दानवाः कृताः। वज्रेण चैन्द्रिहस्ताग्र विमुक्तेन तथा परे। केचिद्विनेषुरसुराः केचिन्नष्टा महाहवात्। भक्षिताश्चापरे काली शिवदूती मृगाधिपैः। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये निशुम्भवधो नाम नवमोऽध्यायः।